हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह। ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम्। यस्याम् हिरण्यम् विन्देयम् गामश्वम् पुरुषानहम्। अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम्। श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम्। कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम्। पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम्। चन्द्राम् प्रभासाम् यशसा ज्वलन्ते श्रियम् लोके देवजुष्टामुदाराम्। ताम् पद्मिनीमेम् शरणमहम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। शक्र उवाच। शाकम्भर्यास्तु कवचं सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे कथय षण्मुख। स्कन्द उवाच। शक्रशाकम्भरी देव्या कवचं सिद्धिदायकं कथयामि महाभाग शृणु सर्वशुभावहम्। अस्य श्रीशाकम्भरी कवचस्य स्कन्दऋषिः शाकम्भरी देवता अनुष्टुप्छन्दः चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। शूलं खड्गं च डमरुं दधानामभयप्रदम् सिंहासनस्थां ध्यायामि देवी शाकम्भरीमहम्। अथ कवचम्। शाकम्भरी शिरः पातु नेत्रे मे रक्तदन्तिका कर्णोरमे नन्दजः पातु नासिकां पातु पार्वती ओष्ठौ पातु महाकाली महालक्ष्मीश्च मे मुखम् महासरस्वती जिह्वां चामुण्डावतु मे रदाम् कालकण्ठसती कण्ठं भद्रकाली करद्वयम् हृदयं पातु कौमारी कुक्षिं मे पातु वैष्णवी नाभिं मेऽवतु वाराही ब्राह्मी पार्श्वे ममावतु पृष्ठं मे नारसिंही च योगीशा पातु मे कटिम् ऊरु मे पातु वामोरुर्जानुनी जगदम्बिका जङ्घे मे चण्डिकां पातु पादौ मे पातु शाम्भवी शिरः प्रभृति पादान्तं पातु मां सर्वमङ्गला रात्रौ पातु दिवा पातु त्रिसन्ध्यं पातु मां शिवा गच्छन्तं पातु तिष्ठन्तं शयानं पातु शूलिनी राजद्वारे च कान्तारे खड्गिनी पातु मां पथि सङ्ग्रामे सङ्कटे वादे नद्युत्तारे महावने ब्राह्मणेनात्मशूलस्य पातु मां परमेश्वरी गृहं पातु कुटुम्बं मे पशुक्षेत्रधनादिकं योगक्षैमं च सततं पातु मे वनशङ्करी। इतीदं कवचं पुण्यं शाकम्भर्या प्रकीर्तितं यस्त्रिसन्ध्यं पठेच्छक्र सर्वापद्भिः समुच्यते। तुष्टिं पुष्टिं तथारोग्यं सन्ततिं सम्पदं च शं शत्रुक्षयं समाप्नोति कवचस्यास्य पाठतः। शाकिनी डाकिनी भूतबालग्रहमहाग्रहाः नश्यन्ति दर्शनात्रस्ता कवचं पठतस्त्विदम्। सर्वत्र जयमाप्नोति धनलाभं च पुष्कलम्। विद्यां वाक्पटुतां चापि शाकम्भर्या प्रसादतः। आवर्तनसहस्रेण कवचस्यास्य वासव। यद्यत्कामयतेऽभीष्टं तत्सर्वं प्राप्नुयाद्ध्रुवम्। शक्र उवाच। शाकम्भर्यास्तु कवचं सर्वरक्षाकरं नृणां। यन्न कस्यचिदाख्यातं तन्मे कथय षण्मुख।